ओके, धन्यवाद। एकवारं मन्त्राणां स्मरणं कुर्मः। त्रयोविंशतिमन्त्रः। शतायुषः पुत्रपौत्रान् वृणीष्व। शतायुषः पुत्रपौत्रान् वृणीष्व। बहून् पशून् हस्ते हिरण्यमश्वान्। बहून् हिरण्यमश्वान्। भूमेर्महदायतनं वृणीष्व। भूमेर्महदायतनं वृणीष्व। स्वयं च जीव शरदो यावदिच्छसि। एतत्तुल्यं यदि मन्यसे वरम्। वृणीष्व वित्तं चिरजीविकाञ्च। महाभूपौ नचिकेतस्त्वमेधि। कामानां त्वा कामभाजं करोमि। ये ये कामा दुर्लभामर्त्यलोके। सर्वान् कामान् छन्दतः प्रार्थयस्व। रामाः सरथाः सतूर्या। न हि दृशालम्भनीया मनुष्यैः। आभिर्मत्प्रत्ताभिः परिचारयस्व। नचिकेतो मरणं मानुप्राक्षीः। शोभावामर्त्यस्य यदन्तकैतत्। सर्वेन्द्रियाणां जरयन्ति तेजः। सर्वं जीवितमल्पमेव। तवैव वाहास्तव नृत्यगीते। अत्र तृतीयवरस्य यदा प्रकरणम् आरब्धं तदा ब्रह्मविद्या गूढविद्या अस्ति। सर्वे ब्रह्मविद्यायाः अधिकारिणः न भवन्ति। अतः नचिकेताः तु स्वयं बालः बालबुद्ध्या याचते अथवा अधिकारित्वमस्ति इति सम्यक् परीक्षणं कृत्वा एव ब्रह्मज्ञानस्य प्रदानं कर्तुं शक्यते। एवं धिया विचिन्त्य यमराजः भिन्नभिन्नानि प्रलोभनानि नचिकेतसः पुरतः स्थापयति। आदौ अस्माभिः दत्तं सर्वेभ्यः जनेभ्यः सामान्यतः यत् प्रियं भवति किम् एका सुन्दरी पत्नी भवेत्, केचन अपेक्षिताः उत्तमाः व्यवहारकुशलिनः पुत्राः भवेयुः, तेषां पालनाय धनं भवेत्, गृहं भवेत्। सामान्यं सर्वेषां हिंदी भाषायां यथा उच्यते रोटी कपड़ा और मकान इति तावत् एवं सर्वेषाम् अपेक्षा भवति। भोजनं भवतु उदरपूर्त्यर्थम् एकं गृहं भवतु अनन्तरं परिवारः, तदेव सर्वेषाम् अपेक्षा भवति। अतः आरभ्य तेन उक्तं शतायुषः पुत्रपौत्रान् वृणीष्व।
तादृशान् पुत्रपौत्रान् भवान् स्वीकरोतु इच्छतु यथा इच्छति अहं दातुं शक्नोमि येषाम् आयुष्यं 100 वर्षाणाम् अकालमृत्युः कस्यापि न भवेत् इत्यादि तेषां पालनाय धनं धान्यं यत्किमपि इच्छति सर्वमपि दातुं शक्यते महती भूमिः अपि तदपि भूमिमपि दातुं शक्नोमि राज्यमपि दातुं शक्नोमि अथवा एतत् समानम् अन्यत् किमपि इच्छति चेत् एतत् तुल्यं यदि मन्यसे वरं यदि एतत् समानम् अन्यत् किमपि इच्छति तर्हि तस्य याचनां करोतु तदपि दातुं शक्नोमि यतः यमराजः स्वयं देवः अस्ति ईश्वरः अस्ति ईशनसामर्थ्यम् अस्ति किमपि दातुं शक्नोति यदिच्छति स्वीकरोतु तावदेव न यदि सर्वमपि भवतः समीपे अस्ति परन्तु भवतः स्वस्य आयुष्यं नास्ति चेत् किं चिरजीविकामपि स्वीकरोतु यावदिच्छति जीवतु एतस्यां भूमौ भवान् राज्यं करोतु कामानां कामभाजं करोमि तथापि अहं वरं दातुं शक्नोमि भवान् यदिच्छति यदिच्छसि त्वं तत् प्राप्तुं शक्यसे त्वया अर्थात् यत्किमपि भवान् इच्छति प्राप्नोतु तादृशमपि सामर्थ्यम् अहं दातुं शक्नोमि एवं यमराजः निरन्तरं वदन्नेव भवति नचिकेताः केवलं मुखमेव पश्यति किमेतत् किम् अपेक्षितं मया याच्यते किम् ईश्वरेण देवेन यमेन उच्यते द्वयोः साम्यमेव नास्ति अतः अस्तु किं किं वक्तुं शक्नोति वदतु इति मौनेन स्थितः एतस्य मुखे प्रतिभावः नास्ति तस्मात् कारणात् यमराजः पुनः अग्रे इतोपि प्रलोभनानि ददाति ये कामा दुर्लभा मर्त्यलोके मृत्यलोके मृत्यलोकस्य एव विषयाः अतः तेषां विषयाणां पूर्त्यर्थं कामनाः मृत्युलोककामनाः भवन्ति स्वर्गलोकस्य विषयाः दिव्यभोगाः सन्ति दिव्यभोगान् अपि भवान् प्राप्तुं शक्नोति तान् सर्वान् अपि भवान् इच्छति एतस्मिन् लोके यदस्ति यत् प्राप्तुम् इच्छति स्वीकरोतु केवलं श्रुतं स्यात् भवता स्वर्गलोके तादृशं किमपि इदानीं यत्र आगतवान् अस्मि इतः अपि भवान् यदिच्छति अहं सर्वं दातुं शक्नोमि स्वीकरोतु तावदेव न इदानीं भवान् स्वयमपि पश्यति मम राज्यसभायां कति सेवकाः सन्ति सेविकाः सन्ति अप्सरसः यदिच्छति स्वीकरोतु यावदिच्छति स्वीकरोतु गन्धर्व अप्सरसाः सन्ति एतेपि नृत्य गीत वाद्य संगीत सहितं सर्वं कथं नेष्यति रथमपि ददामि सरथं नयतु इमाः सरथाः सतुर्याः रामाः नयन्तु सर्वं यदिच्छति एतादृशं किमपि मनुष्यैः प्राप्तुं न शक्यते एव यतः देवलोकसम्बद्धमेव विषयः एषः देवलोके एव प्राप्तुं शक्यते एवं किमपि यद् इच्छति तत् सर्वं दातुं शक्नोमि इति उक्त्वा अन्ततो गत्वा यमराजः किं वदति भवान् एतत् विषये न पृच्छतु येयं प्रेते विचिकित्सा मनुष्ये अस्ति इत्येकेनायमस्ति इति चैके इति मा पृच्छ अर्थात आत्मज्ञानस्य ब्रह्मविषयस्य ब्रह्मज्ञानस्य विषयकः यः प्रश्नः अस्ति तत् मास्तु तत् न पृच्छतु इति एतत् मम कृते एव भवतु एतत् सर्वं श्रुत्वा यदा यमराजः वदति एतत् न पृच्छतु अन्यथा यत् किमपि इच्छति स्वीकरोतु तदा नचिकेताः अपि वदति प्रभो तत्सर्वं सत्यं परन्तु भवता यद् उक्तं तेषाम् आयुष्यं किम् शोभावाः श्वः भविष्यन्ति न भविष्यन्ति अद्य अस्ति श्वः नास्ति अर्थात् किमपि आयुष्यं नास्ति यत् किमपि वस्तु पदार्थं ददाति सर्वमपि कथमस्ति क्षणिकमेव अस्ति सर्वमपि नश्यते एतत् सर्वं स्वीकृत्य अहं किं करिष्यामि पुनः भवान् यत् वदति यत् आयुष्यं ददामि धनं ददामि विषयान् ददामि अप्सरसः सर्वं यदिच्छति स्वीकरोतु इति वदति एतत् सर्वं स्वीकृत्य अन्ततो गत्वा मया भोगः एव करणीयः भोगेन इन्द्रियाणां का स्थितिः भवति भोगेनैव इन्द्रियाणि सर्वाणि समाप्तानि भवन्ति अतः सर्वेन्द्रियाणां जरयन्ति तेजः एते विषयाः अतः तेषां कोऽपि उपयोगिता नास्ति एतेषां विषयाणाम् एकम् अतः मनुष्यः एतस्मिन् जगति जीवति चेत् कियत् जीवितुं शक्नोति बहु किमपि ददाति भीष्म पितामहः अपि इच्छा मृत्युवरं प्राप्तवान् आसीत्
अन्ततो गत्वा सः अपि श्रान्तः देहं त्यक्त्वा इच्छति स्म। कथञ्चिदपि देहं त्यक्तवान्। बहवः केचन चिरजीविनः सन्ति इदानीं वृथा अटन्ति अश्वत्थामं सदृशाः। लोके कार्यं नास्ति। चिरजीवनं प्राप्यपि किं प्रयोजनं? तेन किं साध्यते? अधिकाधिकं जीवनं केषां भवति? भवतां देवानां भवति। भवतामपि एकस्मिन् दिने मरणं भविष्यति। सृष्टिकर्ता ब्रह्मा सोऽपि मरणं प्राप्नोति एकस्मिन् दिने। अतः किम् एतत् जीवनम्? एतत् सर्वं नापेक्षते, भवान् एव स्थापयतु इति एकेन मन्त्रेण सर्वं विषयम् उक्त्वा अनन्तरं नचिकेताः पुनः वस्तुतः अहं कः, भवान् कः, आवयोः सम्बन्धः कः, एतत् सर्वं यत् भवान् वदति तेन जगति एकः अपि मनुष्यः सुखी भविष्यति पूर्णतः इति वक्तुं न शक्यते। वयमपि जानीमः, अस्माकं परिवारे अथवा समीपे बहवः सन्ति। एकमपि जनं पूर्णतः तोषयितुं वयं न शक्नुमः। एकस्मिन् दिने तुष्टः चेत् अपरस्मिन् दिने पुनः रुष्टः। एकस्मिन् दिने सुखे नास्ति चेत् अपरस्मिन् दिने पुनः तस्य मनसि किञ्चित् यत्किमपि कष्टं प्राप्यते एव। अतः एतत् सर्वं यदि पश्यति तर्हि एते सर्वे ये विषयाः मर्त्यलोकस्य विषयाः अथवा स्वर्गलोकस्य विषयाः, सुखं वैभवं सर्वं, तेषां सामर्थ्यं वस्तुतः तत् सामर्थ्यं नास्ति यत् सामर्थ्यम् आत्मज्ञानस्य अस्ति इति बोधयितुम् इदानीं यमराजं, यतः यमराजः प्रलोभनानि दत्तवान्, तेन नचिकेताः यत्किमपि भवतु कठोरवचनेन वक्तुं तु न शक्नोति, यतः गुरुशिष्यसम्बन्धः अस्ति। अतः बहु बुद्धिपूर्वकम् उत्तरम् अग्रिममन्त्रद्वारा ददाति। अग्रिममन्त्रं पश्यामः। तत्र संगतिनिमित्तम् एकः एव शब्दः अस्ति, किंच। किंच इत्युक्ते इतोपि अग्रे। मन्त्रं पठामः। न वित्तेन तर्पणीयो मनुष्यः न वित्तेन तर्पणीयो मनुष्यः लप्स्यामहे वित्तमद्राक्ष्म चेत्वा ईविष्यामो यावदीशिष्यसि त्वम् वरस्तु मे वरणीयः स एव। एक बार उच्चारयामः। न वित्तेन तर्पणीयो मनुष्यो लप्स्यामहे वित्तमद्राक्ष्मचेत्वा जीविष्यामो यावदीशिष्यसि त्वम् प्रच्छेदं कृत्वा पश्यामः। न वित्तेन तर्पणीयः मनुष्यः लप्स्यामहे वित्तम् अद्राक्ष्म चेत्वा जीविष्यामः यावत् ईशिष्यसि त्वं वरः तु मे वरणीयः सः एव। अन्वयः। मनुष्यः वित्तेन न तर्पणीयः कदापि इति पदस्य अध्यारम्भः।
मनुष्यः कदापि वित्तेन न तर्पणीयः। वित्तं लप्स्यामहे त्वा अद्राक्ष्म चेत्, अथवा त्वा अद्राक्ष्म चेत् वित्तं लप्स्यामहे। यावत् त्वम् ईशिष्यसि, जीविष्यामः, तावत् इति पदस्य अध्याहारः करणीयः। यावत् अस्ति यतः तावत्, यावत् त्वम् ईशिष्यसि तावत् जीविष्यामः। वरस्तु मे सह एव, वरस्तु मे, वरणीयः वरस्तु मे सह एव इति अन्वयः। एकैकस्य शब्दस्य अर्थः यद्यपि भाष्ये अस्ति तथापि वित्तेन इत्युक्ते धनेन, संपत्त्या, तर्पणीयः अर्थात तोषणीयः, मनुष्यः मानवः, त्वा अद्राक्ष्म चेत्, त्वा त्वा इत्युक्ते त्वां, त्वा वैकल्पिकं युष्मत् शब्दस्य द्वितीयायाः वैकल्पिकं रूपम् अस्ति त्वा। त्वा अर्थात् त्वां, त्वाम् अद्राक्ष्म, अद्राक्ष्म इत्युक्ते दृष्टवान्, दृष्टवान् चेत्, अद्राक्ष्म चेत्, वित्तम् इत्युक्ते धनं, सम्पत्तिः, वैभवं सर्वमपि लप्स्यामहे, प्राप्स्यामहे। यावत् त्वम् ईशिष्यसि, जीविष्यामः। यावत् इत्युक्ते यावत् कालं, यावत् कालम् इत्युक्ते इदानीम् एषा या सृष्टिः अस्ति, एतस्याः सृष्टेः सृष्टिकर्ता ब्रह्माजी अस्ति। यावत् कालं ब्रह्माजी अस्ति तावत् कालम् एषा सृष्टिः अस्ति। अतः सृष्ट्यन्तं महाप्रलयपर्यन्तं यमराजपदेन भवान् एव भविष्यति। अतः महाप्रलयपर्यन्तं भवान् अस्ति चेत्, भवान् मम गुरुः, अहं भवतः शिष्यः, भवान् शिष्यं मारयिष्यति वा? शिष्यस्य प्राणान् भवान् स्वीकरोति वा? न कदापि स्वीकरोति। कः गुरुः शिष्यं मारयेत्? अतः यावत् त्वम् ईशिष्यसि, याम्यपदे शासनं करिष्यति, तावत् तु अहं जीविष्यामि एव। कः मम मारयिता भवन्तं विहाय? जीविष्यामि। अतः एतत् सर्वमपि मास्तु। एकं किं? पश्यतु, पूर्वं यमराजः द्विधा याचितुम् उक्तवान्। एकं सुखं, वैभवं, समृद्धिः, सम्पत्तिः यदिच्छति। द्वितीयं तदर्थं भोगाय जीवनम्, आयुष्यम्, इन्द्रियाणि, एतत् सर्वम्। अतः एतद्द्वयमपि, एकं तु ईश्वरस्य समीपं गत्वा यदि ईश्वरस्य दर्शनं प्राप्नोति तर्हि सः निर्धनः तिष्ठति इति वक्तुं शक्यते? ईश्वरस्य दर्शनम् एकवारं प्राप्नोति, केदारनाथं गत्वा साक्षात् केदारनाथस्य दर्शनं यदि करोति तर्हि सः निर्धनः भवति? अथवा तस्य कापि अपेक्षा भवति? अपेक्षा अपि न भवति। अपेक्षा चेत् निर्धनोऽपि न भवति। यमराजः ईश्वरः अस्ति, भवतः दर्शनं कृत्वा अहं निर्धनः इति कथं भवितुं शक्नोमि? कथं बोधयति? शब्दैः बहु प्रेमणा विवेकेन नचिकेताः स्व आशयम् इत्युक्ते स्वविनयमपि दर्शयति। पुनः द्वितीयं किमासीत्? द्वितीयः आशयः कः आसीत्? दीर्घम् आयुष्यं, जीवनं। तो भवान् एव अस्ति आयुष्यस्य अपहर्ता। भवान् अस्ति चेत् कः अपहरणं करोति? अपहर्ता अपि कोऽपि नास्ति।
अतः हे प्रभो, हे गुरो, हे परमेश्वर, हे देव, हे अंतक, हे यमराज, एतत् सर्वम् इदानीं यत् प्रलोभनं मम पुरतः स्थापयति मास्तु, त्यजतु। वृथा किमर्थम्? अहम् इदानीम् उत्तीर्णः इति चिन्तयतु। अहं यदिच्छामि, मम यः वरः अपेक्षितः अस्ति तदेव ददातु, तत् पर्याप्तम् इति। अस्तु, भाष्यं पश्यामः। भगवान् शङ्कराचार्यः सम्यक् भाष्यमपि लिखति। न प्रभूतेन वित्तेन न प्रभूते न प्रभूतेन वित्तः तर्पणीयो मनुष्यः तर्पणीयो मनुष्यः न हि लोके वित्तलाभः न हि लोके कस्यचित् तृप्तिकरः दृष्टः कस्यचित् तृप्तिकरः दृष्टः यदि नाम अस्माकं वित्ततृष्णा स्यात् यदि लप्स्यामहे प्राप्स्यामहे इति एतत् वित्तम् अद्राक्ष्म द्रष्टवन्तः वयं चेत् वा त्वां जीविते अपि तथैव जीवितमपि जीविष्यामः यावत् याम्ये पदे त्वम् एषिष्यसि त्वम् एषिष्यसे प्रभुः स्याः कथं हि मर्त्यः त्वया समेत्य अल्पधनायुः भवेत् वरः तु मे वरणीयः सः एव आत्मविज्ञानम् विज्ञानम् न प्रभूतेन वित्तेन तर्पणीयः मनुष्यः। न इति मंत्रस्य शब्दः अस्ति, वित्तेन तर्पणीयः मनुष्यः इति मंत्रस्य शब्दः अस्ति। प्रभूतेन वित्तेन, प्रभूतेन अर्थात अतिशयेन, अत्यन्तेन, बहु अधिकं धनं प्राप्य अपि कः सन्तुष्टः भवति, कः विरमति? वयं बहुवारं कथाः शृणुमः। कश्चन एका श्रेष्ठी आसीत् एकः, तस्य यः कोषाध्यक्षः आसीत्, तत्र हिन्द्यादिभाषायां मुनिम् इति उच्यते, कोषाध्यक्षः आसीत्। सः एकवारं वदति, श्रीमन्, एतस्मिन् जीवने भवता बहु अर्जितं। तदा सः किञ्चित् प्रसन्नः अभवत्। सः वदति, आम् सत्यमस्ति, अद्य एकवारं गणनां कृत्वा वदतु कियत् धनं स्यात् अस्माकं समीपे। तदा सः वदति, अहं तु तित्रवारं गणनां कृतवान्। भवान् पृच्छतु तस्मात् पूर्वमेव। वस्तुतः भवतः पुत्राः, तेषां पुत्राः, तेषां पुत्राः, एवं भवतः सप्तपरम्परा, अर्थात भवतः वंशे जाताः सप्त वंशं यावत् वंशीयाः सुखेन किमपि आकृत्वा जीवनं जीवितुं शक्नुवन्ति, तावत् प्रभूतं धनमस्ति। एतत् श्रुत्वा आनन्दः अनुभूतव्यः भवति वा दुःखम् अनुभूतव्यं भवति? श्रेष्ठी दुःखम् अनुभूतवान्। किमर्थम्?
अग्रिम तेषां पुत्राणां कृते किं तदर्जनीयं खलु। अर्थात यावदपि धनं भवतु, यावती अपि सम्पत्तिः, यावती अपि भूमिः, भूमिं द्रष्टुम् अवसरः नास्ति। कति कर्मकराः सन्ति न जानाति, कति तस्य उद्योगाः सन्ति, कति स्थानेषु सन्ति, कति रूप्यकाणि सन्ति इति कोऽपि वदति चेदपि अनुमानं कर्तुमेव तावदेव। तावदस्ति चेदपि इतोपि अन्यत्र एकः कोशागारः, अन्यत्र एकः यन्त्रागारः, अन्यत्र एकं कति साहसं कुर्वन्तः एव भवन्ति, कदापि समाप्तिः नास्ति। अतः मनुष्यः कदापि वित्तेन तर्पणीयः नास्ति इति मंत्रः, श्रुतिः वदति, वेदमाता वदति। वित्तेन कदापि एकः अपि मनुष्यः तृप्तः भवितुं नार्हति। अहं धनं दत्त्वा कमपि तर्पयामि, संतोषयामि इति चिन्तयामि चेत् मया कर्तुं न शक्यते जीवने कदापि। न हि लोके वित्तलाभः कस्यचित् तृप्तिकरः दृष्टः। भगवान शंकराचार्यः वदति वृत्तिलाभः धनलाभः, अर्थात वित्तलाभः धनलाभः। कोऽपि धनं प्राप्य परिश्रमेण अथवा एवमेव लॉटरी इत्यादि द्वारा कथंचित् अपि धनं प्राप्नोति चेत् तस्य एषः वित्तलाभः कदापि तस्य कृते अलम् इति बुद्धिं न जनयति। पर्याप्तं बहु धनम् अभवत् इति बुद्धिः तु कस्यापि न भवति। यदि नाम अस्माकं वित्ततृष्णा स्यात् लप्स्यामहे, प्राप्स्यामहे, लप्स्यामहे मंत्रस्य शब्दः अस्ति, प्राप्स्यामहे तस्य अर्थः यदि अस्माकं वित्त विषयकी काचित् तृष्णा यदि भवति, नचिकेताः वदति यदि किमपि अहम् इच्छामि इति, अहम् इच्छामि चेत् भवान् ईश्वरः अस्ति मम, अहं भवतः सेवकः शिष्यः, यदा कदापि अहं प्राप्तुं शक्नोमि, तर्हि किमर्थम् एतत् सर्वम् इदानीं स्वीकृत्य संग्रहं करोमि इत्यर्थः। इत्येतत् वित्तम् अद्राक्ष्म, अद्राक्ष्म अर्थात् दृष्टवन्तः, वयम् अहं भवन्तं दृष्टवान् खलु, एकवारम् ईश्वरस्य भवतः दर्शनम् अभवत्, इतः परं मम जीवने कस्य न्यूनता, कापि न्यूनता नास्ति। जीविते अपि तथैव, अर्थात यथा धन विषये तथैव जीवन विषये अपि, जीवन विषये अपि तथैव अस्ति। अहं भवन्तं दृष्टवान् तस्मात् धनस्य मम कापि चिन्ता नास्ति, तथैव भवन्तं दृष्टवान् तेन जीवनस्य अपि मम कापि चिन्ता नास्ति, यतः मृत्योः देवता अपि भवान् एव अस्ति। अतः का चिन्ता मम, यावत् यमराज पदे भवान् विराजमानः अस्ति तावत्तु अन्यः कोऽपि प्राणान् अपहर्तुं न गच्छति, भवान् एव अस्ति। अतः भवतः उपस्थित्यां भवतः शिष्यस्य मरणं न संभवति एव। तदर्थं त्वम् ईशिष्यसि, ईशिष्यसि अर्थात् ईशिष्यसि इति ईश धातुः आत्मनेपदी अस्ति, परस्मैपदी नास्ति। अतः भगवान भाष्यकारः भाष्ये ईशिष्यसे इति लिखति, ईशिष्यसि, ईशिष्यसे, ईशिष्यसे। ईश ऐश्वर्ये धातुः अस्ति, आत्मनेपदी अस्ति, तस्मादत्र ईशिष्यसे इति लिखितम्। ईशिष्यसे प्रभुः स्याः, प्रभुः स्याः अर्थात भवान् एव स्वामी अस्ति, ईश्वरः अस्ति। यावत् कालं भवान् ईश्वरः अस्ति तावत् कालपर्यन्तम् अहं मरणं कथं प्राप्तुं शक्नोमि, मम मृत्युः न संभवति। कथं हि मर्त्यः त्वया समेत्य अल्पधनायुः भवेत्, एतद् बहु उत्तमं वाक्यमस्ति। त्वया सम यथा त्वया समीपं समीपं समेत्य, समीपम एत्य समेत्य, त्वत्समीपम् आगत्य, अर्थात भवान् स्वयं ईश्वरः अस्ति, ईश्वरस्य समीपम् आगत्य
तदपि ईश्वरस्य गृहे तस्य धामनि दिनत्रयम् उषित्वा रात्रित्रयं वासं कृतवान् अस्ति। तस्मात् वरत्रयं प्राप्नोति इदानीं। पुनः इदानीं तस्य पुरतः तस्य सभायामपि अस्ति। एवं भवतः पुरतः स्थित्वा कश्चन, अहं तु भवतः शिष्यः अस्मि, कश्चन मनुष्यः, मर्त्यः, मर्त्य अर्थात् मनुष्यः, यः कश्चन अपि मनुष्यः किङ्करः भवतः समीपम् एकवारम् आगच्छति चेत् सः निर्धनः तथा च अल्पायुः, एतद्द्वयमपि कथमपि न सम्भवति। भवन्तं दृष्ट्वा एव तस्य आयुष्यं वयम् अवगन्तुं शक्नुमः। ध्रुवसदृशाः भक्ताः अभवन्। महाभागवतकथायाम् एतेषां चरित्रम् आगच्छति। प्रह्लादः, ध्रुवः, एतेषाम् आयुष्यम् एते भगवन्तं प्राप्तवन्तः, ईश्वरं प्राप्तवन्तः। ईश्वरं प्राप्य साक्षात् ईश्वरः तेषां पुरतः आगत्य यदा दर्शनं ददाति, तादृशानाम् एतेषाम् आयुष्यं वयं जानीमः कति युगपर्यन्तं शासनं कृतवन्तः। ईश्वर समीपं गच्छति, अनन्तरं तु नियमः अस्ति यमराजस्य पुस्तके अपि, यस्य मुखे विष्णोः नामानि सन्ति अथवा नामस्मरणम् अस्ति, तत्र यमदूतैः न गन्तव्यम्। साक्षात् ईश्वरस्य दर्शनं कृतवान् अस्ति, तत्र यमदूताः कथं गन्तुं शक्नुवन्ति? तमेव आशयम् अत्र भगवान् शङ्कराचार्यः प्रकटयति। यः मर्त्यः अपि कश्चन त्वया समेत्य कथं हि अल्पधनायुर्भवेत्। अल्पधनम् अल्पश्च आयुः, अल्पं च आयुः, एतद्द्वयमपि कथं भवेत्, अर्थात् नैव सम्भवति इति आशयम् उक्त्वा इदानीं नचिकेताः यमराजं प्रति स्पष्टतया किं वदति? इतः परं कृपया प्रलोभन विषयकी परीक्षा मास्तु। मम अधिकारित्वम् अस्ति वा नास्ति इति प्रष्टुं शक्नोति। अहं ब्रह्मविद्यायाः अधिकारी अस्मि वा नास्मि इति प्रष्टुं शक्नोति। परन्तु एतादृशम् उत्तरं प्राप्य अत्र अधिकारी कः उच्यते? ब्रह्मविद्यायाः अधिकारी कः अस्ति? तत्त्वबोधे आसीत्, वाक्यं स्मर्यते? साधनचतुष्टय सम्पन्नः। साधनचतुष्टय सम्पन्नः ब्रह्मविद्यायाः तत्त्वबोधस्य अधिकारी भवति। साधनचतुष्टयं नाम विवेक, वैराग्य, वैराग्यं, षड् संपत्तिः, क्षमादि षट् सम्पत्तिः, मुमुक्षुत्वम्। मुमुक्षुत्वं चेति इति साधनचतुष्टयमस्ति। इदानीं यमराजः किं किं दातुम् उक्तवान्? एकमपि अंशं स्पर्शमपि कर्तुं नचिकेताः इष्टवान् न इष्टवान्, अर्थात् वैराग्यमस्ति प्रखरम्। इदानीम् इन्द्रियाणां तेजः विषयभोगेन जरयन्ति इत्यादि वाक्यानि अपि वदति। न कश्चनपि धनद्वारा तोषयितुं शक्यः, तस्य तुष्टीकरणं न सम्भवति इति विवेकवचनानि सन्ति तस्य। अर्थात् धनविषयं, कर्मविषयं तथैव ब्रह्मविषयम् अपि तस्य मनसि स्पष्टतया अस्ति। ब्रह्मविषयः अपि ब्रह्मविषयमपि स्पष्टतया जानाति। इत्युक्ते विवेकी अपि अस्ति। पुनः क्षमादि षट्क संपत्तिरपि अस्ति। इंद्रियेषु निग्रहः अस्ति, बाह्येन्द्रियेषु अंतरेन्द्रियेषु निग्रहः अस्ति, तितिक्षा अपि अस्ति। एवं पश्यामः चेत् मुमुक्षुत्वमपि अस्ति, यतः आत्मज्ञानम् अपेक्षते। मुमुक्षुत्वं नास्ति चेत् आत्मज्ञानविषयकं प्रश्नं कोऽपि कर्तुं न शक्नोति। एवं चेत् नचिकेतसि
एतत् स्पष्टतया अस्माभिः अनुभूयते। सः पूर्णतः आत्मज्ञानस्य अधिकारी अस्ति। अतः इतः परं प्रश्नस्य परीक्षायाः अवकाशः नचिकेतसः नास्ति इति स्पष्टम्। तदर्थं नचिकेताः किं वदति? वरस्तु मे वरणीयः सः एव। मया सः एव वरः अपेक्षितः अस्ति, सः एव वरणीयः अस्ति यः आत्मज्ञानविषयकः अस्ति, आत्मज्ञानं प्रति यदस्ति तदेव इति। इदानीं पश्यतु, यत्र उत्कृष्टं प्राप्तुं शक्यते तत्र यदि अहं निकृष्टम् इत्युक्ते अतिसामान्यं याचे। अहम् इत्युक्ते मम विषये वदामि, परन्तु सर्वेषां विषये वक्तुं शक्यते। राज्ञः पुरतः गत्वा राजा यदि वदति भवान् किम् इच्छति स्वीकरोतु, यदिच्छति ददामि। तत्र गत्वा यदि सः किं वदति, भवतः पुरतः फलानि सन्ति किल, ततः 5 फलानि ददातु इति स्वीकृत्य आगच्छति। राजा अस्ति, यदि पृच्छति तर्हि सः भूमिं यावदिच्छति दातुं शक्नोति स्म, धनं यावदिच्छति दातुं शक्नोति स्म, अथवा तत्र तस्य राज्ये कुत्रचित् सम्यक् उद्योगमपि दातुं शक्नोति स्म। राजा आसीत् खलु, प्रसन्नः, पृष्टवान् किम् इच्छति, तस्य पुरतः वदति भवतः राज्यम् इच्छामि चेत् राज्यमपि ददाति, राजा खलु। परन्तु किं स्वीकृत्य आगतवान्? 5 फलानि। अर्थः कः? तस्य पुरतः उत्कृष्टतरम् उत्कृष्टतमं यत् किमपि प्राप्तुं शक्यं भवति, तस्य स्थाने यदि अत्यन्तं सामान्यं स्वीकृत्य आगच्छति तर्हि सः बुद्धिमान् वा मूर्खः? इदानीं यमराजः यद्यपि वैभवं सुखं समृद्धिं सर्वं दातुं शक्नोति, परन्तु यमराजः ब्रह्मज्ञानं दातुमपि समर्थः अस्ति। ब्रह्मज्ञानं प्राप्य कस्यापि विषयस्य अपेक्षा नास्ति, स्वयमेव सः सच्चिदानन्दः अस्ति। आनन्दं प्राप्तुं कुत्रचित् विषयं प्रति गन्तव्यं न भवति, सुखं प्राप्तुं विषये सुखस्य अन्वेषणं करणीयं नास्ति। एतादृशी या विद्या अस्ति तां विद्यामपि यमराजः दातुं समर्थः अस्ति, विश्वस्य त्रिलोकसुखमपि दातुं समर्थः अस्ति। त्रिलोकसुखं ब्रह्मविद्या, द्वयोः तुलनां कुर्मः चेत् किं श्रेष्ठं, कुत्र श्रेष्ठता अस्ति? ब्रह्मविद्या श्रेष्ठा अस्ति। श्रेष्ठायाः ब्रह्मविद्यायाः अपेक्षया यदि अहं, नचिकेता चिन्तयति, तस्य शब्दान् अहं वदामि, श्रेष्ठायाः उत्तमायाः ब्रह्मविद्यायाः अपेक्षया तत्स्थाने यदि अहम् एतत् सामान्यं सुखं समृद्धिं अप्सर प्रभृतयः अप्सरसः इत्यादयः एताः सर्वाः अथवा एतान् सर्वान् एतत् सर्वम् अहम् इच्छामि चेत् अहं मूर्खः एव खलु। कुत्र ब्रह्मविद्या, कुत्र एतत् सर्वं सामान्यं नश्वरं सर्वं नष्टं भवति, तादृशं जगत्, जगतः सुख समृद्धि सर्वम् इति चिन्तयति। अर्थात् यत्र उत्कृष्टं प्राप्तुं शक्यते तत्र यदि अहं निकृष्टम् अतिसामान्यं याचे तर्हि अहं मूर्खः एव इति नचिकेतसः चिन्तनमस्ति। तस्मात् तदेव आत्मज्ञानं याचितुं स्वाभिप्रायम् अग्रिममन्त्रद्वारा नचिकेता प्रदर्शयति। अग्रिममन्त्रं प्रति गच्छामः।
अत्र संगति निमित्तम् एकः एव शब्दः अस्ति यतः। द्वयोः संगतिं दर्शयति। यतः यतः इत्युक्ते यस्मात्। यस्मात् इत्युक्ते त्रिलोक सुख वैभवस्य अपेक्षया आत्मविद्या श्रेष्ठा अस्ति। अहं वैभवं सुखं किमपि न इच्छामि, मम तु आत्मज्ञानम् अपेक्षते। यदि अहं त्रिलोक संबद्धं किमपि इच्छामि चेत् भवान् मम परमेश्वरः अस्ति, अहं भवतः शिष्यः अस्मि, अहं स्वाभाविकतया प्राप्तुं शक्नोमि। अतः तद्विषयकं चिन्तनं मम नास्ति इति अर्थः अभवत् यतः। यस्मात् एवम् अस्ति तस्मात् इति संगतिः अस्ति। मंत्रं पश्यामः। अजीर्यताममृतानामुपेत्य वीर्यन्मर्त्यः क्वधस्थः प्रजानन् विद्यायन् वर्णरति प्रमोदान् अति दीर्घे जीविते को रमेत। दीर्घे जीविते रमेत। प्रमोदान रमेत। अजीर्यताम अमृतानाम उपेत्य जीर्यन् मर्त्यः क्वधस्थः प्रजानन् अभिध्यायन् वर्णरति प्रमोदान् अति दीर्घे जीविते कः रमेत। अन्वयं पश्यामः। अजीर्यताम् अमृतानाम् उपेत्य सामान्यमस्ति। जीर्यन् मर्त्यः क्वधस्थः प्रजानन्। वर्णरति प्रमोदान् अभिध्यायन् अति दीर्घे जीविते कः रमेत। अत्र जगतः त्रिलोकस्य यत् वैभवम् अस्ति, संपत्तिः अस्ति, तत् मर्त्यलोकस्य या संपत्तिः यत् वैभवम् अस्ति तत् द्वयोः स्तरं सूचयति। अस्माकं पुरतः वस्तुद्वयं स्थाप्यते। सामान्यतः इदानीम् अहं न जानामि, न चिन्तयामि, परन्तु पूर्वं भारते जनानाम् अमेरिकां प्रति बहु तथा आकर्षणमासीत्। केवलम् अमेरिकां गन्तुमेव न, अमेरिकातः किमपि वस्तु आगतं चेत्
तादृशमेव एकं वस्तु भारते उत्पन्नं स्थापितं चेदपि द्वयोः मध्ये किम् इच्छति स्वीकरोतु, अमेरिकातः आगतं वस्तु स्वीकरोतु, भारतात् प्राप्तं न स्वीकुर्यात्। किमर्थं? तस्य मनसि उत्कृष्टता तत्र स्थापिता अस्ति। एतत्तु केवलं मर्त्यलोकविषये अस्ति। स्वर्गलोकविषये अस्ति चेत् स्वर्गलोकस्य कन्या मर्त्यलोकस्य कन्या, कन्याद्वयमस्ति चेदपि विवाहं कर्तुं कमपि बालकं पृच्छामः चेत् स्वर्गलोकस्य कन्यां स्वीकर्तुं गच्छति। एतत् सामान्यम् उदाहरणम् अस्ति, केवलं कन्या एव न, पुरुषविषये अपि तथैव भवति। तात्पर्यं किमस्ति? उत्कृष्टं यदस्ति तत् त्यक्त्वा तदधः विद्यमानं स्वीकर्तुं कागच्छेत्। एकं। द्वितीयम्, इतोपि नचिकेतसः वैचारिकी तुलना एव अत्र प्रदर्श्यते। द्वितीयं किमस्ति? भवतः पुरतः बहुविध विषयाः सर्वेपि स्थापिताः। महामहालयः अस्ति, कति सेविकाः, अनुचर्याः, अनुचराः, दासदासाः, अनन्तरं कतिविध भोजनार्थम् अपि कति पाकशालाः सन्ति। एका एव भिन्न भिन्न पाकशाला, एकस्यां पाकशालायां केवलं भिन्न भिन्न शतशः मधुरवस्तूनां निर्माणं प्रचलति, एकत्र केवलं शाकादीनां निर्माणं प्रचलति, एकत्र केवलं भर्ज्यादिपदार्थानां निर्माणं। पश्यामः चेत् कति पाकशाला, कति डिपार्ट् एकस्य कृते एव। चिन्तयतु, यदिच्छति किञ्चित् खादति त्यजति, सः भिन्नः विषयः। परन्तु एवं सर्वं खादित्वा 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 अपि तेषां विषयाणां चिन्तनं कृत्वा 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 अपि अभिध्यायन्नपि विचारयन्नपि कदा पर्यन्तं तदेव खादिष्यति? कदा पर्यन्तं? तथा स्थितिः अस्ति। किञ्चित् तस्य नासिकातः एकं चिक्कणमपि आगच्छति चेत्, यदि सः चिक्कते तदानीमपि जनाः, कति सेवकाः आगत्य पुरतः एकः वस्त्रं, करवस्त्रं स्वीकृत्य आगच्छति, कश्चन एकं जलं स्वीकृत्य आगच्छति, कश्चन पात्रं स्वीकृत्य आगच्छति। कति सेवकाः सन्ति? एकस्मिन् दिने सः वदिष्यति, अरे भो त्यजतु, किञ्चित् शान्ततया अहं स्थातुम् इच्छामि इदानीं। तथापि न त्यजन्ति। एवं एतत् सर्वं प्राप्य अपि चिन्तयन् भोगं कुर्वन् अपि सः यज्जीवति, अस्तु मृत्युः नास्ति, जीवनमेव अस्ति चेदपि सः कः तत्र वस्तुषु रमेत् इति आशयम् अत्र प्रकटयति। अजीर्यताम् इत्युक्ते येषां जरा नास्ति इत्युक्ते देवाः, तेषाम् अमृताम् इत्युक्ते अमृतधर्माणां ये अमराः सन्ति, अमरणधर्माः सन्ति। देवानां विषये किम् उच्यते? स्वभावद्वयमस्ति देवानाम्। एकं तु कदापि ते वृद्धाः न भवन्ति, इत्युक्ते तेषाम् एकः अपि केशः कदापि श्वेतः न भवति। तेषाम् आयुष्यं किम् इति प्रष्टव्यं चेत्, यद्यपि सृष्टेः आरम्भतः सः अस्ति, तथापि तस्य आयुष्यं पश्यति चेत् अधिकाधिकं 30 वर्षीयः इत्येव भवति। ततोपि अधिकम् आयुष्यं तस्य न भवति। एतत् सर्वं वदामि चेत् तत् स्वर्गस्य अपेक्षा मास्तु, भवतां कृतेपि वदामि। तत्सर्वं वृतः स्वर्गः अपि अन्ततो गत्वा तु बन्धनमेव अस्ति। शृङ्खला स्वर्णस्य उत लौहस्य शृङ्खला एव अस्ति। अतः स्वर्गस्य एवं एतादृशं वर्णनं करोमि चेत् मनसि स्वर्गस्य अपेक्षाः मा सन्तु इति किञ्चित् गुरुः अस्मि, तथापि अतः वदामि। स्वर्गस्य विषये वदन्नासं, तत्र वस्तुद्वयम् इत्युक्ते
अजीर्यताम् अमराणाम् उपेत्य यदस्ति तेषां समीपं गत्वा तद्विषये वदन्नासम् तेषां जरा न भवति वृद्धावस्था न भवत्येव सदा सर्वदा ते युवा एव तिष्ठन्ति युवनः एव एकं द्वितीयं तेषां मृत्युः नास्ति अर्थात अमरणधर्माः सन्ति ते मरणं न प्राप्नुवन्ति जीवन्ति मृत्युः नास्ति इत्युक्ते एतत् सापेक्षितमस्ति तेषां सृष्टिपर्यन्तं जीवनमस्ति इति सापेक्षतायां सृष्टेः समाप्ति समये तेऽपि समाप्ताः भविष्यन्ति तेऽपि अव्यक्ते एतस्मिन् जगति अर्थात अव्यक्तायां मायायां ते अपि लयं प्राप्स्यन्ति पुनः तेषां पूर्वजन्म कर्म अनुसारं पुनः तेषां जन्म भविष्यति अर्थात ते पुनः मनुष्याः भवितुं शक्नुवन्ति पुनः देवाः एव भवेयुः इति नास्ति इति विषयः अजीर्यताम् अमृतानाम् अजीर्यताम् इत्युक्ते जरावस्थारहितानाम् अमृतानाम् इत्युक्ते अमरणधर्माणाम् उपेत्य इत्युक्ते समीपं गत्वा जीर्यन्मर्त्यः एकत्र किमस्ति एकस्य लोकस्य स्वभावः अजीर्णम् अमृतत्वमस्ति अपरस्य लोकस्य स्वभावः जीर्यन्मर्त्यः इत्युक्ते जीवन मृत्युः जन्म प्राप्नोति मरणं प्राप्नोति अत्र वृद्धत्वं प्राप्नोति जीर्णतां प्राप्नोति मृत्युमपि प्राप्नोति अमरः अपि नास्ति अर्थात मृत्युलोके स्थितः जीर्यन्मर्त्यः क्वधस्थः क्वधस्थस्य विशेषणमस्ति क्वधस्थः क्वधस्थः इत्युक्ते कु इत्युक्ते पृथ्वी क्वधस्थः इत्युक्ते अधः पृथिव्यां विद्यमानायां पृथिव्यां स्थितः मनुष्यः इत्युक्ते अधः भूमौ वर्तमानः यः मनुष्यः अस्ति सः मनुष्यः कीदृशः अस्ति जीर्यन्मर्त्यः अस्ति अर्थात जरादि अवस्थां मरणादिकं मृत्यु इत्यादिकं सर्वं तस्य भवति तादृशः अस्ति एतत् सर्वमपि प्रजानन् सम्यक्तया सः जानाति एवं सः जानाति इत्युक्ते सृष्टेः धर्मं सः जानाति माण्डूक्य उपनिषदि क्षम्यतां मुण्डकोपनिषदि यः ब्रह्म विद्यायाः अधिकारी अस्ति ब्रह्म विद्यां प्राप्तुं सः कथं चिन्तयति तदर्थं श्रुतिः स्वयं वदति परीक्ष्य लोकान् कर्मचितान् ब्राह्मणः निर्वेदमायात् नास्त्यकृतः कृतेन परीक्ष्य लोकान् कर्मचितान् ब्राह्मणः निर्वेदमायात् नास्त्यकृतः कृतेन अर्थात समग्रस्य लोकस्य परीक्षणं कृत्वा परीक्ष्य लोकान् परीक्ष्य इत्युक्ते स्वर्गलोकः इत्युक्ते कः स्वर्गलोकस्य पदार्थाः इत्युक्ते के स्वर्गलोके विद्यमानाः ते के तेषाम् आयुष्यं तेषां जीवनं किं ते कथं तत् लोकं प्राप्तवन्तः इति एकम् अधस्तनलोकाः एते विषयाः एतद्विषये आहत्य सर्वम् अन्ततो गत्वा एकेन अक्षरेण तेन किं ज्ञातं कैलकुलेटेड उत्तरं तस्य किम् आगच्छति सर्वमपि संसारः एव अर्थात स्वर्गं गत्वा भोगं कृत्वा जीवनं प्राप्य पुनः अत्रागमनम् अत्र स्थित्वा तपः कृत्वा स्वर्गगमनम् आहत्य किमस्ति गमनागमनं मुक्तिः नास्ति संसारः एव अस्ति जन्म मृत्यु एव अस्ति जन्म प्राप्तिः मृत्योः प्राप्तिः तावदेव अस्ति इति सम्यक् ज्ञात्वा परीक्ष्य किं निर्णयं करोति नास्ति अकृतः कृतेन कृतेन कर्मणा अकृतः मोक्षः नास्ति
कर्म द्वारा कदापि मोक्ष प्राप्ति न संभवति इति सः जानाति। एतत् ज्ञात्वा अनन्तरं सः श्रोत्रियं ब्रह्मनिष्ठं गुरुं गच्छति। समित्पाणिं श्रोत्रियं ब्रह्मनिष्ठं तस्य समीपं सः गच्छति आत्मज्ञानार्थं ज्ञानं प्राप्तुं। तात्पर्यं किमस्ति? तमेव अंशम् अत्रापि नचिकेतसः मुखात् वर्ण्यते। अर्थात एतत् सर्वं यः जानाति, किं किं जानाति? मर्त्य अधः विद्यमानाः, मर्त्यलोके विद्यमानाः जनाः, तेषां स्थिति तत्सर्वं मृत्युलोके, अर्थात ये जीवन मरण युक्ताः सन्ति, ये ये अजराः अमराः सन्ति, तान् सर्वान् अपि सम्यक् ज्ञात्वा एवं यदि सर्वं जानाति, पुनः अविध्यायन् किं वर्णरति प्रमोदान्। वर्णाः इत्युक्ते रस, येषु उदाहरणं यथा शोभनाध्यासः भवति, सौन्दर्यं। सामान्यतः स्वर्गलोकस्य सौन्दर्यं विशेषमस्ति, अतः सौन्दर्यं सुन्दरतां तदेव अस्ति। वर्णसम्बद्धं, वर्ण इति उपलक्षणमस्ति। रतिः इत्युक्ते रमणं यत्र विशेष रस प्राप्ति इत्यादि। रतिः वर्ण रति प्रमोदान्, अर्थात वर्ण रति प्रमोदाः इत्यादयः। प्रमोदाः इत्युक्ते आनन्दादि विषयाः सन्ति, यत्र विषयम् आनन्दं प्राप्नोति तत्र अतिदीर्घे जीविते, बहुदीर्घम् आयुष्यमस्ति चेत् अतिदीर्घे जीविते कः रमेत्? एतेषु पदार्थेषु यद् भवान् यच्छन् अस्ति तत्र कः रमणं करिष्यति? इत्युक्ते यः बुद्धिमान् अस्ति सः तु रमणं न करिष्यति। कः रमणं करिष्यति? यः मूर्खः अस्ति, संसारस्य विषयमेव इच्छति, केवलं सुखम् इच्छति, तद् सः इच्छेत् तादृशं। स्वर्गं गत्वा तत्रापि एकं कुटुम्बं करोमि, तत्रापि पुत्राः भवन्तु, यथा इन्द्रस्य पुत्राः आसन् तादृशाः, तत्र गत्वा करोमि, तत्र करोति सः। अत्र किमस्ति? अत्र पुत्रपौत्रान् करोमि चेत् बहु कार्यं करणीयं भविष्यति। मम कृते धनमर्जनीयं, पत्न्याः कृतेपि धनमर्जनीयं, पुत्राणां कृतेपि धनमर्जनीयं। स्वर्गं गच्छति चेत् मम कृते धनार्जनस्य आवश्यकता नास्ति, पत्न्याः कृतेपि धनार्जनस्य आवश्यकता नास्ति, पुत्राणां कृतेपि नास्ति स्वर्गे। अतः स्वर्गं गत्वा एतत् सर्वमपि यदि इच्छति तर्हि सः वस्तुतः महामूर्खः एव, बुद्धिमान् तु नास्ति एव। यतः सर्वमपि जगदेव अस्ति। यावत् जीवनं यावत् कर्तुं करोति, यत् किमपि करोति, तस्य समाप्तिः नास्ति इत्यर्थः। शिष्टम् अग्रे पश्यामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य ओम शांति हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। धन्यवाद। चेत् प्रष्टुं शक्यते, 5 निमेषाः सन्ति। धन्यवादः स्वामीजी, प्रणमामि। धन्यवादः। ओम। धन्यवादः। धन्यवाद।